दर्शयामि य एवं वेद योपामागतनं वेद आगतनभान् भवति विदोत्रमन्त्रपुष्पाञ्जलिं समर्पयामि मूलमन्त्रमिदास्यान् विद्वा प्रदस्तेना समर्प्य प्रार्थ्या देवी गौरी जगन्माता ईश्वर प्रियवल्लभे जपहोम प्रवृतोहं देहि मे श्री जनन्यां प्रार्थ्या जनन्यां श्रावयेते ओम गणानाहं द्वा गणपति हुमवागे कपिं कवीनामुमस्रवस्तमो जयतराजं ब्रह्मणसुरान् शृण्वन्नोतविश्रीदसादनौ श्रीमहागणपतये नमः वायुस्वेदशिखतुर्गगा संवत्सरो विषुवर्णेः नित्यास्तेऽनुसरात्सवः सुब्रह्मण्यो गुं सुब्रह्मण्यो ओम सां सों सर्वणभव सुब्रह्मण्याय नमः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवन्दना प्रज्योमुक्षी यमामृताः ओम महाभुवं परमेश्वराभ्यां नमः गौरी विमा ईश्वरीजार्धक्षते गवती दुपदी साजुदुष्पदी अष्टापदी नवपदी विभूषी सहस्राक्षरा परमेभ्यो वन्ने ओम ग्रां क्लीं गौर्यै नमः ओम वाहर्ताविव समृद्धो वाहर्त प्रतिवर्तये जगदपितरो वन्दे पार्वती परमेश्वरो भूतनाथसदानन्द सर्वभूतदयावरा रक्ष रक्ष महाबाहु शास्त्रे तुभ्यं नमो नमः धर्मशास्त्रे नमः ओम भूपतये नमो विनाशकाय ओम भुवनपतये नमो विनाशकाय ओम भूतानापतये नमो विनाशकाय नमः भद्रं ददातु भद्रं करुणे विशृणुयाम देवाः भद्रं पश्येमाक्षिभिर्यजत्राः शरीरङ्गे दुर्वांशस्तनो विगे विषेमदेवगितं यदायुगो स्वस्तिनगिन्द्रो वृत्तस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्चोरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः ॐ नमो नमादे सर्वधूमां वागि वागि समन्तादे त्वं वाङ्मयस्वं चिन्मयः त्वमानन्दमयस्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तत्तिष्ठति सर्वं जगदिदं तगिलयमेष्यति सर्वं जगदिदं तयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्परिमितामतानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारेस्तोषि नित्यं त्वं शक्तित्रयात्मकः वां योगिनो ध्यायन्ते नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमाः त्वं ब्रह्मपूर्ववस्सुवरा बभूव गणादिं पूर्वं चार्यावर्णादेहिं सुलनन्दनो अनुस्वारपरतरः अर्धेन्दुवसितं तथा तारेण युक्तम् एतत्तव मनस्वरूपम् गकारपूर्वरूपम् आहारो मध्यमरूपम् अनुस्वारसान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सगुङ्गिता सन्दिगे सैषा गणेशविद्या गणः ऋषिगे निःसृद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्गस्तं पाशमङ्कुशधारिणौ अभयं वरदं हस्तेर्ददानं मूषिकध्वजं